व्यक्तं सनातनं स्वस्ति प्रजाभ्य परिपालयन्तां न्यायेन मार्गेण ब्रह्मजीसा गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। काले वर्षदपर्जन्यः पृथिवी सस्यशालिनी देशोऽयं क्षोभरहितः भूसुराः सन्तु निर्भयाः। महद्भ्यो नमः श्रीगुरुभ्यो नमः स्वामिनः स्वस्ति मंत्रार्थाः सत्याः सबलाः सन्ति भवन्तः महान्तः अनुगृह्णन्तु। अस्याः देवदेव्यायाः महादेव्यायाः अखिलाण्डकोटि ब्रह्माण्डनायिक्यायाः अखिल भुवनमातृकायाः जगज्जनन्यायाः जगदाम्बिकाकारिण्यायाः इच्छाज्ञान क्रियाशक्तिस्वरूपिण्यायाः अकुण्ठकण्ठध्वनि सिंहवाहनाधिरूढायाः जलगंटेश्वर भामभाकल्यायाः श्रीमते अखिलाण्डेश्वरम्बिकायाः अनुष्ठितेऽस्मिन् शारदा नवरात्रि महोत्सव मंगल मध्ये चतुर्थदिने सायंधनीय मंडपाराधनेन सुप्रीता सुप्रसन्ना वरदो भुक्त्वा सर्वेषां लक्षार्चन भवे कैङ्कर्यपराणां श्री जलगंटेश्वर धर्मस्थापन निर्वाहकर्तॄणां सर्वेषां समस्त भक्त महाजनानां निरोगाः निरुपद्रवाः आढ्याः आर्याः सदा आचार संपन्नाः भूयात्मति भवन्तः महान्तः न गृह्णन्तु। आलयं नित्यं पूर्णाराधनं भूयात्मति भवन्तः महान्तः न गृह्णन्तु। सर्वे जनाः सुखिनो भवन्तु समस्त सन्मङ्गलानि सन्तु। अयं धर्मः उत्तरोत्तरमघवृद्धोऽस्तु देशोऽयं निर्भोत्रमोऽस्तु। सर्वं श्री अखिलाण्डेश्वरीम्बिकायाः दिव्यचरण कमलपादार्पितं भवतु। योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति। चन्द्रमा वापां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। गौरीमिवाय सलिलानि तक्षते कवते दुपति सा चतुष्पति अस्याः